नमः। शुभ मध्याह्नम्। अद्य अहं डॉक्टर मदन कुमार झा, सहायकाचार्यः, शिक्षाशास्त्र विभागः, केन्द्रीय संस्कृत विश्वविद्यालयः, श्री महाराजा रणवीर परिसरः, कोट भलवाल, जम्मू। अस्माकं यत् शास्त्र परंपरा वर्तते तत्र विशिष्य शास्त्रेषु भारतीयानां संकल्पना या भवति तस्मिन् विषये शिक्षाशास्त्रं कथं भारतीयशास्त्रं भवति इति अत्र यत्नेन प्रतिपादय। तत्र शिक्षाशास्त्रस्य या संकल्पना भवति सर्वमपि वस्तुतः यत् ज्ञानमस्ति भगवतः श्रीमुखादेव निःसृतं। तस्य प्रमाणं वर्तते अनादिनिधना नित्या वायुत्सृष्टा स्वयंभुवा आदौ वेदमयी दिव्या यतः सर्वाः प्रवृत्तयः। अतः वेदाः अस्माकं प्रमाणं। तदर्थं योगो ज्ञानं तथा सांख्यं विद्या शिल्पादि कर्म च एतत् सर्वं जनार्दन मुखात् निःसृतम् इति प्रमाणत्वेन विष्णु सहस्रनाम्नेऽपि उच्यते। पुनः बहूनि शास्त्राणि सन्ति। तेषु शास्त्रेषु प्राथम्यं भजते शिक्षाशास्त्रम्। तत्र कारणं किम् अस्ति? यदि परंपरां यदि वयं पश्यामः तर्हि भारतीय परंपरायां गुरोः स्थानं महत्वपूर्णं वर्तते। स च गुरु शिष्य संबन्धः विश्वस्मिन् विश्वे अपि ज्ञान परंपरायां प्रथितः। तत्र उदाहरणत्वेन उच्यते त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि, ऋतं वदिष्यामि, सत्यं वदिष्यामि, तन्माम् अवतु, तद् वक्तारम् अवतु, अवतु माम् अवक्तारम्। अतः गुरु शिष्ययोः कश्चन महान् संबंधः तत्र दृश्यते। न केवलम् एतावत्, यदा शिक्षा कार्यक्रमः प्रारभ्यते स्म तत्र उच्यते स्म आमायन्तो ब्रह्मचारिणः स्वाहा, रामायन्तो ब्रह्मचारिणः स्वाहा। अनया रीत्या अस्माभिः बहूनि उदाहरणानि शास्त्रेषु द्रष्टुं शक्यते। न केवलम् एतावत्, अपितु भारतीय शिक्षाशास्त्र परंपरायां अज्ञानतिमिरान्धस्य ज्ञानाञ्जन शलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरुवे नमः इति। अनन्तरम् अदुसोमा सदगमय तमसोमा ज्योतिर्गमय इति। अनन्तरं विद्यया अमृतम् अश्नुते सा विद्याया विमुक्तये। एतत् सर्वं शास्त्रवचनानि अस्माकं पुरतः विद्यते। तानि शास्त्राणि कथं शिक्षाशास्त्रम् अस्माभिः वक्तुं शक्यते इत्युक्ते तत्र उदाहरणत्वेन उपनिषदः वचनमिदं तैत्तिरीयोपनिषदः आचार्यः पूर्वरूपम् अन्तेवासी उत्तररूपम् विद्या सन्धिः प्रवचनं संधानम् इति अधिविद्यम्। नाम इदानीं ये पाश्चात्याः कथयन्ति त्रिमुखी शिक्षा, द्विमुखी शिक्षा, परन्तु अस्माकं शास्त्रेषु वस्तुतः आचार्यः यः भवति सः शिक्षकः पूर्वरूपत्वेन आसीत्। अन्तेवासी नाम यः छात्रः विद्यार्थी आसीत् सः उत्तररूपेण तत्र संज्ञा बोध्यते। विद्या यः विषयः अस्ति शिक्षा, अनन्तरं मेथड प्रवचनं संधानम् एवं प्रतिपादितं वर्तते। अतः शास्त्रं प्रमाणम्, शास्त्र प्रमाणिकाः वयम् इत्येव अत्र उच्यते। अग्रे कथम् एतादृशं शास्त्रं छात्रः अधिगच्छति चेत् उच्यते गुरु शुश्रूषया विद्या पुष्कलेन धनेन वा अथवा विद्यया विद्या चतुर्थी नैव विद्यते। नाम गुरु शिष्य परंपरायां यावत् पर्यन्तं गुरोः आशीर्वादः न भवति गुरु सेवा अतएव उच्यते खलु आज्ञा गुरूणां या विचारणीया। अतः एवं रूपेण भारतीय शिक्षा व्यवस्थायां गुरोः सेवा द्वारा विद्यायाः प्राप्तिः भवति स्म। अतएव शिष्य चित्तापहारकाः इति उच्यन्ते स्म। इदानीं
शिष्य वित्तापहारकाः सर्वे संजाताः सन्ति। अतः तदपि उदाहरणम्। अनन्तरं विद्या नाम विद्या द्वारा एव विद्या प्राप्तिः, आत्मबुद्धि सुखकरी गुरु बुद्धि विशेषकरी इति प्रमाणम्। अनया रीत्या भारतीय शिक्षायां, भारतीय शास्त्र शिक्षा व्यवस्थायां नाम शिक्षा शब्दः द्विविधा प्रयुज्यते। एका शिक्षा शब्दः वस्तुतः शिक्ष्य विद्योपादने इत्यस्मात् धातु निष्पन्नः विद्यारूपं कुरूपाणां विद्याधनं सर्वधन प्रधानत्वेन बोध्यते। अतः विद्याधनं सर्वधन प्रधानम्। द्वितीय शिक्षा शब्दः यत् भवति तत्र उच्चारणत्वेन नाम वाग्भूषणं भूषणं, यतोहि वाण्येका समलंकरोति पुरुषं मधुवातारितायते मधुक्षरन्ति सिन्धव ऊर्जा मधुमती वाक् इति। अतः एतत् सर्वं यतोहि जिह्वाग्रे लक्ष्मी वसति, विद्या जिह्वां विद्यानिधिः पातु। अतः अनया रीत्या शिक्षा शब्दस्य अर्थः विद्या शिक्षा इति। विद्यापि कथं? विद्विचारणे, विद्सत्तायां, विधिर्लाभे, अनया रीत्या तत्र उदाहरणं समुपलभ्यते। द्वितीयं यत् उच्चारणशास्त्रम् अस्ति, शिक्षा नाम तत् शास्त्रं येन वेदमन्त्राणाम् उच्चारणं शुद्धं सम्पादयेत्। वेदे स्वरस्य प्राधान्यं वर्तते, स्वरज्ञानं च शिक्षायत्तम्। अत एवेदं शिक्षाशास्त्रं वेदांगत्वेन परिगण्यते। अथ शिक्षां व्याख्यास्यामः वर्णः, स्वरः, मात्रा, वलं, साम, अनया रीत्या तत्र प्रतिपादितम् उपनिषदि। तत्र वर्णो अकारादिः स्वरोदात्तादि युक्तः प्रयत्नः, एतत् सर्वं स्थान प्रयत्न, साम निषादादि, संतानो विकर्षणादि, एतत् सर्वं शिक्षायाः प्रयोजनत्वेन प्रतिपादितं वर्तते। अन्यत्रापि उदाहरणं समुपलभ्यते, यथा स्वरवर्णाद्युच्चारण प्रकारो यत्र शिक्ष्यते उपदिश्यते सा शिक्षा। अतएव उच्यते मंत्रो हीनः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाहः स वाग्व्रजो यजमानं हिनस्ति यथेन्द्र शत्रुः स्वरतो अपराधात्। नाम एकः शब्दः सम्यक् ज्ञातः सुष्ठु प्रयुक्तः स्वर्गे लोके च कामधुक् भवति। न केवलम् एतावत्, यः अध्ययनं करोति तस्य माता पितरो अपि स्वर्गे महीयते। एवं शास्त्रेषु प्रमाणत्वेन प्रतिपादितं वर्तते। अनन्तरम् इयं शिक्षा कथं प्रदेया अस्माभिः, तस्य कीदृशी रीतिः स्यात्? तत्र उच्यते पाणिनि शिक्षायां माधुर्यम् अक्षर व्यक्तिः पदच्छेदस्तु सुस्वरः धैर्यं लय समर्थं च षडेते पाठका गुणाः। केचन उत्तम पाठकाः भवन्ति, केचन अधम पाठकाः भवन्ति। कथं? तत्र परिमाणं किं, तत्र प्रमाणं किं? प्रमाणत्वेन तत्र मानकं शिक्षायां प्रतिपादितं वर्तते। गीति शीघ्री शिरः कंफी यथा लिखित पाठकः अनर्थज्ञो अल्पकंठश्च षडेते पाठका गुणाः पाठकाधमाः भवन्ति। अतः अनया रीत्या उत्तम पाठकस्य अधम पाठकस्य प्रतिपादनम् अस्माकं भारतीय शिक्षा शास्त्रेषु एव समुपलभ्यते, नान्यत् क्वचित्। अनया रीत्या अग्रे यदि वयं पश्यामः तर्हि पुनः इदानीम् अस्माकं शंका भवति, किं नाम शास्त्रम्? अतः शासनात् संशनात् शास्त्रम्, शास्त्रम् इति अवधीयते। शासनम् अपि द्विविधं भवति। तत्र शास्त्रलक्षणत्वम् इत्थं प्रतिपादितम्। शास्त्रपदस्य अर्थद्वयं शासनं संशनं चेति। शासनमपि द्विविधं, प्रवृत्तिः निवृत्तिः। जानामि धर्मं न च मे प्रवृत्तिः, जानामि अधर्मं न च मे निवृत्तिः। अतः शासनार्थे शास्त्रं क्रिया प्रेरकम्, अतः पुरुषतन्त्रम्। संशनार्थे शास्त्रं ज्ञान परमतः, अतः वस्तुतन्त्रम्।
अनया रीत्या एतादृशम् उदाहरणं शास्त्रेषु प्रतिपादितं वर्तते इति वयं जानीमः। पुनः उच्यते प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतिकेन वा पुंसां येनोपदिश्येत तच्छास्त्रम् इति अवधीयते। यत् पुंसां नित्येन अनित्येन वा प्रवृत्तिं निवृत्तिं वा अवबोधयति तदेव शास्त्रं, तदेव ज्ञानम्। अतः नहि ज्ञानेन सदृशं पवित्रमिह विद्यते। अतः तत्स्वयं योग संसिद्धः ज्ञानेनात्मनि विन्दति। अतः पुरुषः यदा ज्ञानेन परिपूर्णः भवति तदा उद्धरेत् आत्मना आत्मानम् आत्मानम् अवसादयति। अनया रीत्या यदि वयं पश्यामः तर्हि एतादृशं ज्ञानं तस्य अधिगमस्य सोपानानि अथवा अधिगमस्य 100% ज्ञानं कथं प्राप्तुं शक्यते? तत्र पुनः प्रमाणत्वेन प्रस्तूयते। आचार्यात् पादम् आधत्ते पादं शिष्यः स्वमेधया पादं स ब्रह्मचारिभ्यः पादं कालक्रमेण च। शिष्यः आचार्यात् पादभागं ज्ञानं प्राप्नोति। अतः आत्मबुद्धि सुखकरी गुरु बुद्धि विशेषकरी स्वीया बुद्धिशक्त्या अपरं पादभागं संपादयति। सहाध्यायीभ्यः सतीर्थ्येभ्यः अन्यत् पादभागम् आसादयति। कालक्रमेण अपरं पादभागं ज्ञानं प्राप्नोति। एतादृशी शिक्षा व्यवस्था केवलं भारतीय शिक्षा शास्त्रेषु एव अस्माभिः प्राप्तुं शक्यते। पुनः आधुनिकाः ये शिक्षाशास्त्रिणः सन्ति, शिक्षाशास्त्र विशारदाः ये सन्ति, ते कथयन्ति पेडगॉगी इति, नाम शिक्षणशास्त्रम्। तर्हि शिक्षणशास्त्रं यत् भवति, द मेथड एंड प्रैक्टिस ऑफ टीचिंग, especially as an academic subject for theoretical concept। परंतु भारतीयानां केवलं theoretical principles न आदि। किमर्थम्? गुरोस्तु मौन व्याख्यानं शिष्याः छिन्न संशयाः। अतः उच्यते किं मननं निदिध्यासनं पूर्णबोधस्य कारणम्। अतः एतत् सर्वं पूर्णबोधस्य कारणम् आसीत्। तदर्थं सब्जेक्ट बेस्ड पेडागॉगीज इति भारतीय शिक्षा व्यवस्थायाम् अस्माभिः द्रष्टुं शक्यते। इदानीं पुनः शंका भवति, पेडागॉगीज एजुकेशन उभयोः शब्दयोः कश्चन महान् भेदः कृतः अस्ति पाश्चात्य शिक्षाशास्त्रेण। इदानीं एजुकेशन इज द ट्रांसमिशन ऑफ नॉलेज एंड स्किल्स एंड द डेवलपमेंट ऑफ कैरेक्टर ट्रेस। परंतु भारतीयानां संकल्पना किम् आसीत्? आचार्यवान् पुरुषो वेद। अनन्तरं विवेकानन्दस्य संकल्पना का आसीत्? आत्मनः मोक्षार्थं जगत् हिताय च। अनया रीत्या वयं यदि पश्यामः तर्हि ज्ञानं कौशलेन सह, व्यवहारः ज्ञानेन सह, अतः भावनायाः विकासः अनन्तरम् अंतर्निहित शक्तीनां विकासः एव शिक्षायाः मूलोद्देश्यम् आसीत्। शास्त्रेषु तत् सर्वं समुपलभ्यते। तत् प्रमाणीकुर्वन्ति महान्तः आध्यात्मिक शिक्षाविदः श्री अरविन्दो महोदयः। ते कथयन्ति एजुकेशन इज द प्राइमरी व्हीकल फोकस अचीविंग what he termed integrated perfection। नाम अंतःकरणेषु, अंतःकरणं नाम बुद्धिः, ज्ञानं, विवेकः, एतादृशानां विकासः अस्माभिः। किमर्थम् इत्युक्ते विद्या बुद्धि उत्तमा, विद्या बुद्धि उत्तमा भवति। अतः कहते हैं ना, मनः सर्व विकारात्मा बुद्धि विज्ञान रूपिणी। अतः बुद्धि ज्ञान रूपिणी भवति। अतः पंचतंत्रेषु हितोपदेशेषु चाणक्य नीतिषु अस्माभिः बहूनि उदाहरणानि समुपलभ्यन्ते। यतोहि बहुभिः उदाहरणैः, सचित्र उदाहरणैः हितोपदेशेषु कथं बालानां बोधनं भवेत्, उपायः शिक्षमाणानां बालानां उपलालना असत्ये वर्तमनि स्थित्वा ततः सत्यं समीहते इति भर्तहरेः प्रमाणवाक्यम्। अतः पेडागॉगी शब्दः तस्य अपेक्षया भारतीयानां यः शब्दः शिक्षाशास्त्रम् अस्ति तत् अहं चिन्तयामि अस्माभिः
वक्तुं शक्यते तत् प्रामाणिकम्। अनन्तरं विवेकानन्दः श्रेष्ठतमपुरुषः विंशतिशताब्देः कथयति कीदृशी शिक्षा अपेक्षते। We want that education by which character is formed, the strength of mind is increased, the intellectual is expanded, and by which one can stand on one's own feet इति। अतः सेल्फ रिलियंट नाम आत्मनिर्भर भारतं यदि वयं द्रष्टुम् इच्छामः तर्हि आत्मनिर्भरतायाः विकासः अस्माभिः केवलं भारतीय शिक्षा शास्त्रेणैव कर्तुं शक्यते। तत्र कारणं किम्? विद्या वितर्को विज्ञानं स्मृतिः तत्परता क्रिया यस्येते षड् विद्यन्ते तस्य देवः सहायकृत्। अतः विद्यायाः विकासः, वितर्क नाम विशिष्ट तर्कः नाम लॉजिकल डेवलपमेंट, एतत् सर्वं सहजेन भवति स्म, तस्य कृते अधिकः श्रमः नापेक्षते स्म। अतएव विवेकानन्दः अग्रेपि कथयति एजुकेशन इज द मैनिफेस्टेशन ऑफ डिवाइन परफेक्शन प्रेजेंट ऑलरेडी इन मैन। डिविनिटी इज द मैनिफेस्टेशन ऑफ द रिलीजन ऑलरेडी इन मैन। नाम रिलीजन शब्देन तत्र धर्म विशेषः स्वीक्रियते, अपि तु धर्मः इत्युक्ते कर्तव्यम्। अतः कर्तव्यमेव कर्तव्यं प्राणैः कण्ठगतैरपि, अकर्तव्यम् अपि न कर्तव्यं प्राणैः कण्ठगतैरपि। एतादृशी संरचना या उदात्त विचारः वस्तुतः भारतीय शिक्षायां वर्तते। तत्सेव समर्थनं महात्मा गांधी महोदयाः अपि कुर्वन्ति। तेषाम् अपि अभिप्रायः अस्ति by education I mean an all-round drawing of the best in child and man in body, mind and spirit। किमर्थम् इत्युक्ते यदि युवा स्यात् साधु युवाध्यायकः आशिष्टः बलिष्ठः दृढिष्ठः कदा भवितुमर्हति यदा तस्य वस्तुतः पंचकोशस्य विकासः क्रियते। तादृश संरचना भारतीय शिक्षा शास्त्रेषु अस्माभिः प्राप्तुं शक्यते। अतएव न केवलं भारतीयाः तस्य समर्थनं कुर्वन्ति, अपि तु पाश्चात्याः अपि उदरीकुर्वन्ति। पाश्चात्य दार्शनिकेषु अन्यतमः दार्शनिकः भवति अरिस्टोटल महोदय। तेषां वचनम् इदम् अस्माभिः सुग्राह्यम्। एजुकेशन इज द educating the mind without educating the heart is no education at all। तथैव उच्यते अस्माकं शास्त्रे तु यथा चित्तं तथा वाचि, यथा वाचि तथा क्रिया, चित्ते वाचि क्रियायां च साधूनाम् एकरूपता। अतः एवं रूपेण भारतीय शिक्षायाः संकल्पना अन्ते आध्यात्मिका भावनायाः विकासः, परोपकार भावनायाः विकासः, पर सेवार्थ विकासः, तत्सर्वम् ईशावास्यमिदं सर्वं यत्किञ्चित् जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृधः कस्यचित् धनम्। एवं विचाराः सन्ति अस्माकम्। अतएव अन्ते तदेव कथयामि, अस्माकं शास्त्रं सर्वत्र अतिशयते। अतः भारतीय ज्ञान परंपरायां भारतीय आधारित शिक्षा शास्त्रस्य प्रसारः अस्माभिः करणीयः। अन्ते शुभकामनाभिः विरम्यते। सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मङ्गलं भवतु। अतः लोकाः समस्ताः सुखिनो भवन्तु। धन्यवादः।